ओम सर्वदेवादिवादिव्याधि विनाशिनी सर्वव्याधि विनश्यतु। नमः सूर्याय सन्ताय सर्वरोग विनाशिनी मम भगवत्वा प्रसिद्ध परमेश्वर। ओम सर्वसंकटदारिद्र शत्रुनाशय नाशय सर्वरोग सूर्यनारायण पुष्पं समर्पयामि। एतद्यामि नमस्करोमि नमः। प्रदक्षिणं कुर्यात् सप्तवार प्रदक्षिण। ओम नमः सवितुर्मङ्गलदीप्तिकरं विशालं रत्नप्रभं दिव्यमनादिरूपं दारिद्र्य दुःख कारणं च पुनातुमं सवितुर्वरेण्यं। ओम जनमण्डलादेवगणेशुगुणितं विप्रेषुरिधारणं तम देवदेव प्रणमामि सूर्य पुनातुमं सवितुर्वरेण्यं। मम धर्मण्डलज्ञान पुनात्मं सवितुर्वरेण्यं। नमस्कारं।